इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा। तीव्रायाः वर्षायाः अनन्तरं भूस्खलनस्य गृहस्य च पतनस्य कारणेन 27 जनाः मृताः। ऋतुविभागेन आगामिनं 7 दिनं यावत् क्षेत्रे प्रचण्डा वृष्टिः अनुमिता। श्रीशाहः राज्यनेतृभिः सह वार्तां कृत्वा आवश्यक सहयोगाय निगदितवान्। गृहमन्त्रिणा अमितशाहेन प्रोक्तं यत् केन्द्रप्रशासनं आपराधिक न्याय प्रणाल्यां न्यायिक साक्ष्य आधारित दृष्टिकोणाय प्राथमिकतां प्रददाति। व्यावसायिक एलपीजी वातीन्धनस्य मूल्यं 24 रूप्यकैः अपचितम्। भारत मंगोलिया इत्यनयोः संयुक्त सैन्य अभ्यासस्य 17 संस्करणं प्रारभ्यते। अपि च आईपीएल क्रिकेट स्पर्धायाम् अद्य अहमदाबादे मुम्बई इंडियन्स दलं पंजाब किंग्स दलं च सम्मुखीकरिष्यतः। इदानीं वार्ताः विस्तरेण। तीव्रायाः वर्षायाः अनन्तरं भूस्खलनस्य गृहस्य च पतनस्य कारणेन 27 जनाः मृताः। ऋतुविभागेन आगामिषु 7 दिनेषु क्षेत्रे प्रचण्डवृष्टिः अनुमिता। पूर्वोत्तर 6 राज्येषु मध्यमात् प्रचण्डवृष्ट्या सामान्यं जीवनं भृशं प्रभावितम्। अधिकारिभिः पुष्टिः कृता यत् तीव्रया वर्षया भूस्खलनं गृहपतनं च जातम्। अनेन कारणेन 27 जनाः मृताः। 27 पीडितेषु अरुणाचलप्रदेशतः 9, मेघालयतः 6, असम मिजोरम प्रदेशाभ्यां 5, त्रिपुरा नागालैंड प्रदेशाभ्यां च एकः इत्थं सूचना वर्तते। मिजोरमे विगत 3 दिवसेषु आकस्मिक जलौघस्य भूस्खलनस्य च कारणात् 5 जनाः मृताः। श्री अमितशाहेन राज्यस्य नेतृभिः सह वार्ता कृता। आवश्यक सहयोगाय च सः प्रतिज्ञापितवान्। ऋतुविभागेन आगामिषु 7 दिवसेषु देशस्य ईशानभागे प्रचण्डवृष्टिः भविष्यति इति पूर्वानुमानं कृतम्। एतेन सह दक्षिणप्रायद्वीपीय भारते केरले माहे कर्णाटके च इत्यत्र बुधवासरपर्यन्तं वज्रपातेन प्रचण्डवायुना विद्युत्प्रवाहेन च सह प्रचण्डवृष्ट्याः आशंका प्रकटिता। बुधवासरपर्यन्तं जम्मूकश्मीर लद्दाख गिलगित बाल्तिस्तान मुजफ्फराबाद हिमाचलप्रदेश उत्तराखण्ड पंजाब हरियाणा चण्डीगढ़ दिल्ली नगरेषु अपि एतादृशी स्थितिः अनुमीयते। विभागेन आगामि दिनत्रयपर्यन्तं पश्चिमराजस्थाने धूलिकायाः वात्यानां च पूर्वानुमानं कृतम्। गृहमन्त्रिणा अमितशाहेन प्रोक्तं यत् केन्द्रप्रशासनम् आपराधिक न्याय प्रणाल्यां न्यायिक साक्ष्य आधारित दृष्टिकोणाय प्राथमिकतां प्रददत् अस्ति। कोलकातायाः राजेरहाटे नवीन केन्द्रीय न्यायिक विज्ञान प्रयोगशाला भवनम् उद्घाटयन् शाहः प्रोक्तवान् यत् फोरेंसिक मूलभूत संरचनायाः पुनरुद्धारः अस्य प्रयासस्य महत्वपूर्णः अंशः अस्ति। भारत सरकार की ओर से हर जिले में एक फोरेंसिक मोबाइल वान के लिए हर राज्य को सहायता ऑफर की है। हमने दूरदर्शिता के साथ कानून 24 में आया, 20 में हम नेशनल फोरेंसिक साइंस यूनिवर्सिटी की स्थापना कर चुके थे। 29 किलोग्राम भारयुतं व्यावसायिक एलपीजी वातीन्धनस्य मूल्यम् अद्यारभ्य तैलसमवायैः 24 रूप्यकैः न्यूनम् अभवत्। एतेषां वातीन्धनानां संशोधितं मूल्यम् अधुना दिल्ल्यां 23,17,1700 अस्ति। गृहीय एलपीजी वातीन्धनस्य शुल्कं तथैव भविष्यति। अस्मिन् वर्षे अप्रैल मासे पूर्वं गृहीय एलपीजी वातीन्धनस्य मूल्यं 1,40 रूप्यकाणि यावत् न्यूनं जातम्।
संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सिन्दूराभियानस्य अन्तर्गतं भारतस्य निरन्तर प्रयासानां भागत्वेन तथा च आतंकवादं विरुध्य भारतस्य सिद्धान्तगतस्य दृढनिश्चयस्य च वृत्तेः अनुरूपं संसद सदस्यैः सह 7 सर्वदलीय प्रतिनिधिमण्डलानि स्वस्य प्रसार कार्यक्रमेण सह विभिन्नेषु देशेषु सन्ति। आतंकवादं प्रति शून्यसहिष्णुतायां भारतस्य दृढं सन्देशं प्रतिनिधिमण्डलानि सर्वप्रकारैः प्रकटयन्ति प्रसारयन्ति च। शशि थरूरस्य नेतृत्वे स्थापितं प्रतिनिधिमण्डलम् अद्य ब्राजील देशस्य आधिकारिक यात्रायां ब्रासिलिया नगरं सम्प्राप्नोत्। शशि थरूरः अवदत् यत् ते ब्राजील देशे दृढरचनात्मक विमर्शं कर्तुम् उत्सुकाः सन्ति। शिवसेना सांसदः श्रीकान्त शिन्दे इत्यस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलं लाइबेरिया देशे अस्ति। वार्ताहरैः सह वार्तालापे श्री शिन्दे महोदयः उक्तवान् यत् भारत लाइबेरिया देशयोः मध्ये उत्तमः द्विपक्षीयः सम्बन्धः वर्तते। आतंकवादं विरुध्य शून्यसहिष्णुतायाः विषये भारतस्य सन्देशं लाइबेरिया देशः प्रशंसति इति विश्वासं प्रकटितवान्। Both the nations have supported each other, and I am very much positive that this message of Indians that we are carrying to the Liberia will appreciate in a positive way. This message of peace, this message of zero tolerance against terrorism, and the message of our Honorable Prime Minister Narendra Modi ji, and also the message from 1.4 billion Indians will be best appreciated in Liberia. जदयू सांसदः संजय कुमार झा इत्यस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलम् इंडोनेशिया देशस्य सफलयात्रायाः समापनानन्तरम् अद्य मलेशिया देशस्य कुआलालम्पुरं प्राप्तवान्। अल्जीरिया देशे भाजपा सांसदः वैजयन्त पाण्डा इत्यस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलम् अल्जीरिया देशस्य वार्ताहरान् थिंक टैंक इति चिन्तनसमूहस्य सदस्यान् भारतीय प्रवासिनः अल्जीरिया देशे भारतस्य मित्राणि च आतंकवादस्य वैश्विक समाह्वानविषये सूचितवन्तः। भाजपा इति दलस्य सांसदः रविशंकर प्रसादस्य नेतृत्वे सांसदानां प्रतिनिधिमण्डलं लंदन नगरं प्राप्तवत्। आतंकवादं पराजयितुं भारतस्य निर्विवाद प्रतिबद्धतां प्रसारयितुं प्रतिनिधिमण्डलम् अस्मिन् मासे 3 दिनांकपर्यन्तं यूके देशस्य यात्रायां अस्ति। लंदन पहुंच गए हैं। 3 देशों की हमारी यात्रा अच्छी रही, फ्रांस, इटली और फिर डेनमार्क की। आतंकवाद के मामले पर भारत का पक्ष हम प्रभावी रूप से यहां भी रखेंगे और जैसा हमें बाकी जगह वहां के लोगों का समर्थन मिला है वही समर्थन इंग्लैंड में भी मिलेगा, हमें पूरा विश्वास है। भारत मंगोलिया इत्यनयोः संयुक्त सैन्य अभ्यासस्य नोमैडिक एलिफेंटस्य 17 संस्करणं प्रारभ्यते। एषः अभ्यासः मंगोलियायाः उलान बटारे सञ्जायते। एषः अभ्यासः जून मासस्य 13 दिनाङ्कं यावत् प्रचलिष्यति। 78तमे स्वातन्त्र्यदिवसस्य अवसरे अद्यतनात् युव प्रतिभानां कृते विविध प्रतियोगितानाम् आयोजनं प्रशासनेन क्रियते। प्रथम प्रतियोगितायाः विषयः ऑपरेशन सिन्दूर आतंकवादं विरुध्य भारतस्य नीतिं पुनः परिभाषयति इति। एषा द्विभाषीया निबन्ध प्रतियोगिता अस्ति। प्रतियोगितायाः शीर्षाः 3 विजेतारः 10,000 रूप्यकाणां राशिं प्राप्स्यन्ति। इच्छुकाः प्रतिभागिनः प्रतियोगितायां भागं ग्रहीतुं माई.गॉव इति जालपुटं गन्तुं शक्नुवन्ति। आईपीएल क्रिकेट स्पर्धायाम् अद्य अहमदाबादस्य नरेन्द्र मोदी क्रीडाङ्गणे मुम्बई इंडियन्स दलं पंजाब किंग्स दलं सम्मुखीकरिष्यतः। अवधेयं यत् क्रीडा इयं सायं 7:30 भविष्यति। अपि च विजयत्वेन यत् दलं भविष्यति तस्य दलस्य प्रतिस्पर्धा रॉयल चैलेंजर्स बेंगलुरु दलेन साकं नरेन्द्र मोदी क्रीडाङ्गणे मंगलवासरे भविष्यति। उत्तराखण्डे चमोली जनपदस्य उच्चावर्त्यां हिमालय उपत्यकायां स्थितं यूनेस्को विश्वधरोहर स्थल पुष्पाणां घट्टिका उपत्यका राष्ट्रिय उद्यानम् अद्य प्रभृतिः पर्यटकेभ्यः प्रकृति अनुरागिभ्यः उद्घाटितम् इति वार्ताः।